इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः ललितमोहनः तिवारी। आदौ मुख्यवार्ताः। तेलंगानायाम् अद्य प्रातः हैदराबादस्य आवासीय क्षेत्रे दुरापादिते अग्निकाण्डे 17 जनाः मृताः। प्रधानमन्त्री नरेन्द्र मोदी, राष्ट्रपति द्रौपदी मुर्मुः च संवेदना प्रकटितवन्तौ। केन्द्रीय गृहमन्त्री अमित शाह उक्तवान् यत् नरेन्द्र मोदिनः प्रशासनेन विगतेषु 10 वर्षेषु विभिन्नाभिः योजनाभिः स्वास्थ्यक्षेत्रे अभूतपूर्व परिवर्तनानि कृतानि। 7 सर्वदलीय प्रतिनिधिमण्डलम् आतङ्कवादं विरुद्धं सिन्दूराभियान विषये विस्तृतसूचनाः प्रदानाय शीघ्रमेव 32 प्रमुखदेशानां यात्रां करिष्यति। महाराष्ट्रे केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहान एक राष्ट्र एक कृषेः एक दलस्य च लक्ष्यं प्राप्तुं कृषिक्षेत्रे ICAR तथा अन्येषां हितधारकाणां समन्वयस्य आह्वानं कृतवान्। अपि च इण्डियन् प्रीमियर लीग इत्येतस्यां क्रिकेट स्पर्धा मालिकायां जयपुरस्थे सवाई मानसिंह क्रीडाङ्गणे पंजाब किंग्स दलेन 20+200 धावनाङ्कानां लक्ष्यं राजस्थान रॉयल्स दलस्य सम्मुखे स्थापितम्। अथ वार्ताः विस्तरेण। तेलंगानायाम् अद्य प्रातः हैदराबादस्थे चारमीनारस्य समीपे आवासीय क्षेत्रे दुरापादिते अग्निकाण्डे 17 जनाः मृताः, अनेके च व्रणिताः। मृतकेषु 8 बालकाः सन्ति ये 7 वर्षाणि यावत् आसन्, अपि च 6 महिलाः सन्ति। व्रणिताः समीपस्थेषु विविध चिकित्सालयेषु स्थानान्तरिताः सन्ति। गुलजार हाउस क्षेत्रे ग्राउण्ड+2 भवने अग्निकाण्डः सञ्जातः। भूतले अग्निः प्रज्वलितः, पश्चात् उपरि तलद्वयं यावत् प्रसृतः। तेलंगाना आपत्प्रतिक्रिया अग्निसेवा विभागस्य DG Y नागी रेड्डी इत्यनेन उक्तं यत् 11 अग्निशमनवाहनानि, एकः रोबोट च तत्क्षणमेव सेवायां नियोजितः। Around 6:16, fire department got a call. 11 fire engines were dispatched along with sufficient staff. And then 11 people were taken out of the first floor and they were shifted to the hospital. 4 people were rescued from the top floor. The information is 17 people could not survive. अग्निकाण्डस्य कारणम् अधुनापि न ज्ञातम्। कारणस्य अन्वेषणाय आरक्षिबलं सूचितम्। केन्द्रीय कृष्णाङ्गार खनन मन्त्री G किशन रेड्डी इत्यसौ घटनास्थलं गत्वा प्रभावितेभ्यः परिवारेभ्यः सर्वविध सहायतानाम् आश्वासनं प्रदत्तवान्। मुख्यमन्त्रिणा रेवन्त रेड्डी वर्येण प्रभावितजनेभ्यः उत्तम चिकित्सा सहायता प्रदानार्थं सर्वविधोपायान् कर्तुं च अधिकारिणः च निर्दिष्टाः। प्रधानमन्त्री नरेन्द्र मोदी उक्तवान् अग्निकाण्डेन प्राणहानिना सह अतीव दुःखम् अनुभवति। सामाजिकान्तर्जालीय सन्देशे स प्रभावित परिवाराणां कृते शोकं प्रकटितवान्। सः प्रत्येकस्य मृतकस्य परिवारस्य कृते 2 लाख रूप्यकाणाम् अनुग्रहराशेः घोषणां कृतवान्। व्रणितानां कृते च 50,000 रूप्यकाणि प्रदत्तानि भविष्यन्ति। केन्द्रीय गृहमन्त्री अमित शाह उक्तवान् यत् नरेन्द्र मोदिनः प्रशासनेन विगतेषु 10 वर्षेषु विभिन्नाभिः योजनाभिः स्वास्थ्यक्षेत्रे अभूतपूर्व परिवर्तनानि कृतानि। गुजरातस्य मेहसाना मण्डलस्य गोजरियायाः KK पटेलस्य, मधुबेन K पटेलस्य च नरसिंह महाविद्यालयस्य नवनिर्मितस्य भवनस्य उद्घाटनं कुर्वन् श्रीशाह अवदत् यत् अस्मिन् चिकित्सा महाविद्यालये वर्धितानां सौविध्यानां कृते समीपस्थग्रामाणां बहवः निर्धनरोगिणः लाभान्विताः भविष्यन्ति। स अवदत् यत् देशस्य 60 कोटि नागरिकाः आयुष्मान् भारत योजनया लाभान्विताः सन्ति। विगतेषु 10 वर्षेषु एम्स चिकित्सालयस्य च संख्या 7तः 23 यावत् वर्धिता अस्ति। इतः पूर्वं केन्द्रीय गृहमन्त्री अमित शाह परिसमाप्तस्य प्राथमिक कृषि ऋण संघस्य आर्थिक पुनरुत्थानस्य उद्देश्यान्तर्गतं नूतननीतेः योजनानां घोषणां कृतवान्। अहमदाबादस्य विज्ञाननगरे गुजरात राज्य सहकारी संघेन आयोजितं सहकारी सम्मेलनं सम्बोधयन् श्रीशाह पैक्सम इत्येनं पुनः सजीवं कृत्वा देशे सहकारी संरचनानां सुदृढीकरणाय सर्वकारस्य प्रतिबद्धतायां बलं प्रदत्तवान्। सः ऊनविंशत्यधिक-2000 यावत् पर्यन्तं देशे सर्वत्र प्रत्येकस्मिन् पञ्चायत् PACS इत्यस्य स्थापनस्य सर्वकारस्य महत्वाकांक्षी लक्ष्यम् अपि वर्णितवान्। सहकारिणां मध्ये सहकारस्य सिद्धान्ते सर्वकारस्य ध्यानं प्रकाशयन् श्रीशाह अवदत् यत् एतेन उपक्रमेण सहकारी निक्षिपेषु 11,000 कोटि रूप्यकाणां वृद्धिः अभवत्। अस्मिन् आयोजने राज्यस्य 800 यावत् सहकारिणां प्रतिनिधित्वेन 4,000 सहकारी नेतॄणां सहभागिता अभवत्। गुजरातस्य 2 दिवसीय यात्रायां श्रीशाह अहमदाबाद मेहसाना नगरयोः अन्येषु कतिपयेषु कार्यक्रमेषु अपि भागं भजिष्यति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते।
सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चल दूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। 7 सर्वदलीय प्रतिनिधिमण्डलानि आतङ्कवादं विरुद्धं सिन्दूराभियान विषये विस्तृतसूचनाः प्रदानाय शीघ्रमेव प्रमुखदेशानां यात्रां करिष्यन्ति। संसदीय कार्याणां मन्त्री किरेन रिजिजू ह्यः अन्तर्जालीय पटल सन्देशमाध्यमेन प्रतिनिधिमण्डलानां सम्बद्धानां सांसदानां विषये सूचनां प्रदत्तवान्। भारतीय जनता पार्टी इति दलस्य सांसदः वैजयन्त पाण्डावर्यस्य नेतृत्वे प्रतिनिधिमण्डलं सऊदी अरब, बहरीन, कुवैत, अल्जीरिया चेति देशं प्रति गमिष्यति। प्रतिनिधिमण्डले भाजपा दलस्य सांसदः निशिकान्त दुबे तथा एआईएमआईएम इति दलस्य सांसदः असदुद्दीन ओवैसी च स्तः। संसदीय कार्याणां मन्त्री किरेन रिजिजू प्रोक्तवान् यत् 7 प्रतिनिधिमण्डलानि शीघ्रमेव प्रमुखदेशे सह परिचर्चां करिष्यन्ति। सः अवदत् यत् एषः पदक्षेपः आतङ्कवादं विरुद्धं सामूहिकसङ्कल्पत्वेन दृश्यते। एकस्मिन् सामाजिकपटलमाध्यमेन रिजिजू महोदयेन अस्य संयुक्तदलस्य सांसदानां प्रतिनिधिमण्डलीय सदस्यानां सूची प्रख्यापिता अस्ति। 59 सांसदयुक्ताः 7 समूहाः 32 देशानां यात्रां करिष्यन्ति। प्रत्येकस्मिन् प्रतिनिधिमण्डले एकः सेवानिवृत्तः राजनायकः अपि भविष्यति। ऋतुविज्ञान विभागेन अद्य असमराज्ये मेघालये दक्षिणान्तरिकर्णाटके च अतिप्रचण्डवृष्टेः पूर्वानुमानं प्रकटितम्। तत्रोक्तं यत् अद्य त्रिपुरा, अरुणाचलप्रदेशः, तटीयकर्णाटका, केरल, तमिलनाडु, पुद्दुचेरी, तेलंगाना, दक्षिणमध्यमहाराष्ट्र, पश्चिमबंग, सिक्किम, बिहार राज्येषु च अत्यधिकवृष्टिः भविष्यति। महाराष्ट्रे केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहानः एकराष्ट्रियकृषेः एकदलस्य च लक्ष्यं प्राप्तुं कृषिक्षेत्रे ICAR तथा अन्येषां हितधारकाणां समन्वयस्य आह्वानं कृतवान्। श्री चौहानः नागपुरस्य सुरेशभाटसभागारस्य विकसितकृषिसङ्कल्पाभियानस्य विषये हितधारकपरामर्शे विदर्भक्षेत्रस्य कृषकैः सह संवादं कुर्वन् आसीत्। महाराष्ट्रस्य मुख्यमन्त्री देवेन्द्र फडणवीसः राज्यकृषिमन्त्री एड माणिक कोकाटे च अस्मिन् अवसरे उपस्थितौ आस्ताम्। श्री चौहानः अवदत् यत् प्रयोगशाला भूम्यौ मध्ये अन्तरं पूरयितुं सर्वकारः प्रतिबद्धः अस्ति। सः अवदत् यत् कृषिविस्तारपदाधिकारिभिः सह ICAR वैज्ञानिकाः एकसमूहरूपेण ग्रामेषु गत्वा कृषकान् बीजानां नूतनानां विविधतानां विषये, कृषिक्षेत्रे नूतनानां नवीनतानां च विषये शिक्षयिष्यन्ति। हमने तय किया कि हमारे जितने वैज्ञानिक हैं 1 महीना ये किसानों के बीच में रहेंगे, किसानों के गांव-गांव जाएंगे और वहां किसानों को आधुनिक शोध और अनुसंधान के बारे में बताएंगे। यहाँ की मिट्टी कैसी, यहाँ की जलवायु कैसी है, इतनी पानी है तो कौन सी फसल ठीक रहेगी, यहाँ कौन सा खाद डालना चाहिए, यहाँ बीमारियों का प्रकोप कौन सा होगा। ऋतुविज्ञान विभागेन अद्य असमराज्ये मेघालये दक्षिणान्तरिकर्णाटके च अतीव प्रचण्डवृष्टेः पूर्वानुमानं प्रकटितम्। मराठवाड़ा, गुजरात, कोंकण, गोवा इत्येतेषु वज्रपातेन, विद्युतचपातेन, तीव्रवायुना सह वृष्टेः संभावना विद्यते। जम्वां, उत्तरप्रदेशे, राजस्थाने, उत्तरमध्यप्रदेशे च तापतरङ्गस्य स्थितेः अपेक्षा अस्ति। विभागेन अद्य पूर्वमध्यप्रदेशे रात्रौ उष्णस्थितेः पूर्वानुमानं कृतम् अस्ति। इंडियन प्रीमियर लीग इत्येतस्यां क्रिकेट स्पर्धा मालिकायां जयपुरस्थे सवाई मानसिंह क्रीडाङ्गणे पंजाब किंग्स दलेन 20-200 धावनाङ्कानां लक्ष्यं राजस्थान रॉयल्स दलस्य सम्मुखे स्थापितम्। अपरे द्वन्द्वे सायं 7 वादने दिल्ली कैपिटल्स गुजरात टाइटन्स इत्येतयोः दलयोः मध्ये दिल्लीस्थे अरुण जेटली क्रीडाङ्गणे द्वन्द्वं भविष्यति। गतरात्रौ कोलकाता नाइट राइडर्स रॉयल चैलेंजर्स बेंगलौर इत्येतयोः दलयोः मध्ये समायोजितं द्वन्द्ववर्षाकारणेन बाधितम् स्थगितञ्च। एतेन सह कोलकाता नाइट राइडर्स इति दलं प्रतिस्पर्धातः बहिर्भूतम्। मुख्यवार्ताः पुनरेकवारम्। तेलंगानायां अद्य प्रातः हैदराबादस्य आवासीयक्षेत्रे दुरापादिते अग्निकाण्डे 17 जनाः मृताः। प्रधानमन्त्री नरेन्द्र मोदी, राष्ट्रपति द्रौपदी मुर्मू च संवेदना प्रकटितवन्तौ। केन्द्रीय गृहमन्त्री अमित शाह उक्तवान् यत् नरेन्द्र मोदिनः प्रशासनेन विगतेषु 10 वर्षेषु विभिन्नाभिः योजनाभिः स्वास्थ्यक्षेत्रे अभूतपूर्व परिवर्तनानि कृतानि। महाराष्ट्रे केन्द्रीय कृषिमन्त्री शिवराज सिंह चौहान एकराष्ट्रियकृषेः एकदलस्य लक्ष्यं प्राप्तुं कृषिक्षेत्रे ICAR तथा अन्येषां हितधारकाणां समन्वयस्य आह्वानं कृतम्। अपि च इंडियन प्रीमियर लीग इत्येतस्यां क्रिकेट स्पर्धा मालिकायां जयपुरस्थे सवाई मानसिंह क्रीडाङ्गणे पंजाब किंग्स दलेन 20-200 धावनाङ्कानां लक्ष्यं राजस्थान रॉयल्स सम्मुखे स्थापितम्। इति वार्ता।